माँ पार्वती का यह स्तोत्र छूट गया तो समझो भक्ति, शक्ति और शांति का एक अमूल्य अवसर हाथ से निकल गया। जीवन में चिंता क्यों करते हो जब यह स्तोत्र आपके साथ है? बस नित्य सुने। 5 आवर्तन प्रतिदिन सुनने से भक्ति में वृद्धि भी निश्चित है। नमो भगवते वासुदेवाय। इस महाशक्तिशाली स्तोत्र का वर्णन भविष्य पुराण के प्रतिसर्ग पर्व के 30वें अध्याय में मिलता है। इसकी रचना पितृशर्म द्वारा की गई है। इस स्तोत्र में देवी को संपूर्ण प्रकृति, त्रिगुणमयी शक्ति, विद्या, लक्ष्मी, काली और दुर्गा सभी रूपों से प्रणाम किया गया है। अर्थात सृष्टि से लेकर मुक्ति तक सब कुछ माँ की ही शक्ति से संचालित है। जो इस स्तोत्र का भाव समझ लेता है उसके भीतर श्रद्धा, शांति और शक्ति का नया प्रकाश जाग उठता है। अगर आप माँ पार्वती की कृपा, शक्ति और ज्ञान को अपने जीवन में अनुभव करना चाहते हैं तो इस स्तोत्र को श्रद्धा से सुनिए, इसका अर्थ समझिए और माँ को हृदय से प्रणाम कीजिए। जय माँ पार्वती, जय जगत जननी, हर हर महादेव। ऐसे रहस्यमयी और दिव्य स्तोत्र स्तुतियां हम आपके लिए लेकर आते रहते हैं, इसीलिए चैनल को सब्सक्राइब अवश्य कीजिएगा, वीडियो को अंत तक अवश्य देखें और वीडियो के अंत में जय जगदम्बा कमेंट करना न भूले। ऐसे रहस्यमयी और दिव्य स्तोत्र अपने संबंधी जनों से साझा अवश्य करें। आइए सुनते हैं पितृशर्म कृतम पार्वती स्तोत्रम। ओम पितृशर्म कृतम पार्वती स्तोत्रम। पितृशर्मोवाच। नमः प्रकृत्यै सर्वायै कैवल्यायै नमो नमः। त्रिगुणैक्यस्वरूपायै तुरीयायै नमो नमः। महत्तत्त्वजनन्यै च द्वन्द्वकर्त्र्यै नमो नमः। ब्रह्ममातर्नमस्तुभ्यं साहङ्कार पितामही। पृथग्गुणायै शुद्धायै नमो मातर्नमो नमः। विद्यायै शुद्धसत्त्वायै लक्ष्म्यै सत्त्वरजोमयी नमो मातर्विद्यायै ततः शुद्ध्यै नमो नमः। काल्यै सत्त्वतमोभूत्यै नमो मातर्नमो नमः। स्त्रियै शुद्धरजोमूर्त्यै नमस्त्रैलोक्यवासिनि नमो रजस्तमोमूर्त्यै दुर्गायै च नमो नमः। पितृशर्मोवाच। नमः प्रकृत्यै सर्वायै कैवल्यायै नमो नमः। त्रिगुणैक्यस्वरूपायै तुरीयायै नमो नमः। महत्तत्त्वजनन्यै च द्वन्द्वकर्त्र्यै नमो नमः। ब्रह्ममातर्नमस्तुभ्यं साहङ्कार पितामही। पृथग्गुणायै शुद्धायै नमो मातर्नमो नमः। विद्यायै शुद्धसत्त्वायै लक्ष्म्यै सत्त्वरजोमयी नमो मातर्विद्यायै ततः शुद्ध्यै नमो नमः। काल्यै सत्त्वतमोभूत्यै नमो मातर्नमो नमः। स्त्रियै शुद्धरजोमूर्त्यै नमस्त्रैलोक्यवासिनि नमो रजस्तमोमूर्त्यै दुर्गायै च नमो नमः। पितृशर्मोवाच। नमः प्रकृत्यै सर्वायै कैवल्यायै नमो नमः। त्रिगुणैक्यस्वरूपायै तुरीयायै नमो नमः। महत्तत्त्वजनन्यै च द्वन्द्वकर्त्र्यै नमो नमः। ब्रह्ममातर्नमस्तुभ्यं साहङ्कार पितामही। पृथग्गुणायै शुद्धायै नमो मातर्नमो नमः। विद्यायै शुद्धसत्त्वायै लक्ष्म्यै सत्त्वरजोमयी नमो मातर्विद्यायै ततः शुद्ध्यै नमो नमः। काल्यै सत्त्वतमोभूत्यै नमो मातर्नमो नमः। स्त्रियै शुद्धरजोमूर्त्यै नमस्त्रैलोक्यवासिनि नमो रजस्तमोमूर्त्यै दुर्गायै च नमो नमः। पितृशर्मोवाच। नमः प्रकृत्यै सर्वायै कैवल्यायै नमो नमः। त्रिगुणैक्यस्वरूपायै तुरीयायै नमो नमः। महत्तत्त्वजनन्यै च द्वन्द्वकर्त्र्यै नमो नमः। ब्रह्ममातर्नमस्तुभ्यं साहङ्कार पितामही। पृथग्गुणायै शुद्धायै नमो मातर्नमो नमः। विद्यायै शुद्धसत्त्वायै लक्ष्म्यै सत्त्वरजोमयी नमो मातर्विद्यायै ततः शुद्ध्यै नमो नमः। काल्यै सत्त्वतमोभूत्यै नमो मातर्नमो नमः। स्त्रियै शुद्धरजोमूर्त्यै नमस्त्रैलोक्यवासिनि। नमो रजस्तमो मूर्त्यै दुर्गायै च नमो नमः। पितृशर्मोवाच नमः प्रकृत्यै सर्वायै कैवल्यायै नमो नमः। त्रिगुणैक्यस्वरूपायै तुरीयायै नमो नमः। महत्तत्त्वजनन्यै च द्वन्द्वकर्त्र्यै नमो नमः। ब्रह्ममातर्नमस्तुभ्यं साहङ्कार पितामही। पृथग्गुणायै शुद्धायै नमो मातर्नमो नमः। विद्यायै शुद्धसत्त्वायै लक्ष्म्यै सत्त्वरजोमयी नमो मातर्विद्यायै ततः शुद्ध्यै नमो नमः। काल्यै सत्त्वतमोभूत्यै नमो मातर्नमो नमः। स्त्रियै शुद्धरजोमूर्त्यै नमस्त्रैलोक्यवासिनि नमो रजस्तमो मूर्त्यै दुर्गायै च नमो नमः। पितृशर्मोवाच नमः प्रकृत्यै सर्वायै कैवल्यायै नमो नमः। त्रिगुणैक्यस्वरूपायै तुरीयायै नमो नमः। महत्तत्त्वजनन्यै च द्वन्द्वकर्त्र्यै नमो नमः। ब्रह्ममातर्नमस्तुभ्यं साहङ्कार पितामही। पृथग्गुणायै शुद्धायै नमो मातर्नमो नमः। विद्यायै शुद्धसत्त्वायै लक्ष्म्यै सत्त्वरजोमयी नमो मातर्विद्यायै ततः शुद्ध्यै नमो नमः। काल्यै सत्त्वतमोभूत्यै नमो मातर्नमो नमः। स्त्रियै शुद्धरजोमूर्त्यै नमस्त्रैलोक्यवासिनि नमो रजस्तमो मूर्त्यै दुर्गायै च नमो नमः। पितृशर्मोवाच नमः प्रकृत्यै सर्वायै कैवल्यायै नमो नमः। त्रिगुणैक्यस्वरूपायै तुरीयायै नमो नमः। महत्तत्त्वजनन्यै च द्वन्द्वकर्त्र्यै नमो नमः। ब्रह्ममातर्नमस्तुभ्यं साहङ्कार पितामही। पृथग्गुणायै शुद्धायै नमो मातर्नमो नमः। विद्यायै शुद्धसत्त्वायै लक्ष्म्यै सत्त्वरजोमयी नमो मातर्विद्यायै ततः शुद्ध्यै नमो नमः। काल्यै सत्त्वतमोभूत्यै नमो मातर्नमो नमः। स्त्रियै शुद्धरजोमूर्त्यै नमस्त्रैलोक्यवासिनि नमो रजस्तमो मूर्त्यै दुर्गायै च नमो नमः। पितृशर्मोवाच नमः प्रकृत्यै सर्वायै कैवल्यायै नमो नमः। त्रिगुणैक्यस्वरूपायै तुरीयायै नमो नमः। महत्तत्त्वजनन्यै च द्वन्द्वकर्त्र्यै नमो नमः। ब्रह्ममातर्नमस्तुभ्यं साहङ्कार पितामही। पृथग्गुणायै शुद्धायै नमो मातर्नमो नमः। विद्यायै शुद्धसत्त्वायै लक्ष्म्यै सत्त्वरजोमयी नमो मातर्विद्यायै ततः शुद्ध्यै नमो नमः। काल्यै सत्त्वतमोभूत्यै नमो मातर्नमो नमः। स्त्रियै शुद्धरजोमूर्त्यै नमस्त्रैलोक्यवासिनि नमो रजस्तमो मूर्त्यै दुर्गायै च नमो नमः। भविष्यपुराणे प्रतिसर्गपर्वणि द्वितीयखण्डे पितृशर्मकृतं पार्वती स्तोत्रम्।